वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरात् आगतवान्। अहं हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृताचार्यः अस्मि। अद्य श्नान्ता षटु इति सूत्रमधिकृत्य मया अध्याप्यते। अस्मिन् पाठे ये मुख्याः अंशाः वर्तन्ते ते संग्रहेण मया उच्यन्ते। सामान्यतः सूत्रस्य अर्थः, उदाहरणं, प्रत्युदाहरणं च, षट्संज्ञायाम् उपदेशवचनं, शताद्यष्टनोर्नुं नुडार्धं, शतानि इत्यादौ षट्संज्ञा निवृत्तिः, अष्टानाम् इत्यत्र षट्संज्ञा प्रवृत्तिः प्रयोजनम्, उक्तं वा इति वार्तिकं, सन्निपातपरिभाषया शतानि इत्यादौ न दोषः, अष्टनो दीर्घात् इति दीर्घग्रहणं कृतात्वस्यापि षट्संज्ञा ज्ञापकम्, अथवा आकारोऽप्यत्र निर्दिश्यते इति आकारनिर्देशपक्षः। परन्तु आकारनिर्देशे एकाः द्वाभ्याम् इत्यादौ षट्संज्ञापत्तिः प्रदर्श्यते। एवं तर्हि सप्तमे योगविभागः करिष्यते अष्टाभ्य औष् षड्भ्यः लुक् इति, अथवा उपरिष्टात् योगविभागः करिष्यते अष्टन आ विभक्तौ रायः हलीति। यद्येवम् अर्थात् अष्टन आविभक्तौ रायः हलि इति योगविभागाङ्गीकारे प्रियाष्टौ प्रियाष्टाः इति रूपे न सिद्ध्यतः समाधानं यथालक्षणम् अप्रयुक्ते इति। इदानीम् अस्य पाठस्य उपोद्घातः मया उच्यते। श्नान्ता षड् इति सूत्रस्य अर्थः कः इति प्रथमतः अस्माभिः ज्ञातव्यं। शान्ता नान्ता च संख्या षट्संज्ञा स्यादिति सूत्रस्य अर्थः। तत्र षकारान्त संख्यावाचकस्य उदाहरणं षट् इति। षष् शब्दः शान्त संख्यावाचकः, अतः तस्य संख्यावाचकत्वात् षट्संज्ञायां षड्भ्यो लुकु इति सूत्रेण जसः लुक् भवति, षट् इति रूपं भवति। एवं पञ्चन् शब्दः नकारान्त संख्यावाचकः, अतः तस्यापि षट्संज्ञायां तत्र षड्भ्यो लुकु इति सूत्रेण जस्ससोः लुकि पञ्च इति रूपं भवति। अस्मिन् सूत्रे संख्या इति पदम् अनुवर्तते इति कृत्वा शान्त संख्यावाचकस्य नान्त संख्यावाचकस्य च षट्संज्ञा विधानात् पामन् शब्दस्य नान्तत्वेपि संख्यावाचकत्वाभावात् षट्संज्ञा न भवति। एवं विप्रुष् शब्दस्य षकारान्तत्वेपि संख्यावाचकत्वाभावात् षट्संज्ञा न भवति। अतः पामानः विप्रुषः इत्यत्र जस्ससोः लुक् न भवति इति अस्माभिः ज्ञातव्यम्। एवम् अस्मिन् सूत्रे षट्संज्ञायाम् उपदेशवचनम् इति उपदेशवचनं कर्तव्यमिति तत्र भाष्ये वर्तते। कुतः इत्युक्तौ शताद्यष्टनोः नुं नुडर्धम् इति प्रयोजनं तत्र प्रदर्शितम्। उपदेशे शान्ता नान्ता च संख्या षट्संज्ञा स्यादिति। शतानि सहस्राणि इत्यादौ उपदेशे नकारान्तत्वाभावात् षट्संज्ञा निवृत्तिः प्रयोजनम्। अष्टानाम् इत्यादौ अष्टा आम् इत्यवस्थायाम्
इदानीं नकारान्तत्वाभावेपि उपदेशे नकारान्तत्वात् षट्संज्ञा प्रवृत्तिः प्रयोजनम्। अनन्तरम् उपदेशवचनं न कर्तव्यमिति भाष्ये प्रतिपादितं वर्तते उक्तं वा इति वार्तिकम्। तर्हि शतानि सहस्राणि इत्यादौ षट्संज्ञा वारणं कथं भवति, तत्र जस्ससोः लुग्वारणं कथं भवति इत्युक्तौ सन्निपातपरिभाषया वारणं भवति इत्युक्तम्। सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति। तत्र शतान् इ सहस्रान् इ इत्यवस्थायां भवद्भिः किमुक्तं, यदि षट्संज्ञा स्यात् षड्भ्यो लुकु इति सूत्रेण लुगापत्तिः इत्युक्तं किल। परन्तु तत्र जस्ससोः शि आदेशानन्तरं शि प्रत्ययं निमित्तीकृत्य, प्रत्ययम् इति मया उक्तं स्थानिवद्भावेन प्रत्ययत्वम् इति भवद्भिः ज्ञातव्यम्। एवञ्च शि प्रत्ययं निमित्तीकृत्य जातः नुमागमः षट्संज्ञा सम्पादनद्वारा जस्ससोः लुग्निमित्तं न भवति इति परिभाषया वारणं भवति। एवम् अष्टानाम् इत्यत्रापि अष्टा आम् इत्यवस्थायां षट्संज्ञा सिद्ध्यर्थम् उपदेशग्रहणं नैव कर्तव्यम्। तत्र अष्टनो दीर्घात् इति दीर्घग्रहणमेव कृतात्वस्यापि षट्संज्ञा ज्ञापकं भवति इति उपदेशग्रहणं प्रत्याख्यातम्। अनन्तरम् अथवा आकारोऽप्यत्र निर्दिश्यते इत्युक्तम्। श्नान्ताषट् इत्यत्र आकारोऽपि निर्दिश्यते, अर्थात् शान्ता नान्ता आकारान्ता च या संख्या तादृशसंख्यावाचकस्य षट्संज्ञा इत्यर्थः। इदानीम् अष्टा आम् इत्यवस्थायाम् आकारान्तसंख्यावाचकत्वात् अष्टा इत्यस्यापि षट्संज्ञा वर्तते इति कृत्वा षट्चतुर्भ्यश्च इति सूत्रेण नुडागमः सिद्ध्यति। परन्तु आकारनिर्देशपक्षे एकाः द्वाभ्याम् इत्यत्रापि षट्संज्ञापत्तिः तत्र प्रदर्शिता वर्तते। एका इति टावन्तस्य आकारान्तसंख्यावाचकत्वात् षट्संज्ञायां षड्भ्यो लुकु इति सूत्रेण जस्ससोः लुगापत्तिः दोषः। एवमेव द्वाभ्याम् इत्यत्र द्वाभ्याम् इत्यवस्थायाम् आकारान्तसंख्यावाचकत्वात् द्वा इत्यस्यापि तत्र षट्संज्ञापत्तिः दोषः। षट्संज्ञायां तत्र स्वरेपि भेदः कश्चन वर्तते इति भवद्भिः ज्ञातव्यम्। एवं तर्हि सप्तमी योगविभागः करिष्यते इति प्रथमतः समाधानमुक्तं भाष्ये। सप्तमे प्रथमपादे अष्टाभ्य औष् इति सूत्रानन्तरं षड्भ्यः लुकु इति योगविभागः क्रियते। षड्भ्यो लुक् इति एकमेव सूत्रम् अष्टाध्याय्यां वर्तते। इदानीम् अष्टानाम् इत्यत्र अष्टा इत्यस्य षट्संज्ञा सिद्ध्यर्थं षड्भ्यः लुकु इति योगविभागः क्रियते। नाम षड्भ्यः षट्संज्ञकेभ्यः इति भवति। षट्संज्ञकेभ्यः यदुक्तं तत् अष्टाभ्योऽपि भवति इत्युक्तत्वात् तत्र अष्टानाम् इत्यत्र षट्संज्ञा सिद्ध्यति, नुडागमश्च सिद्ध्यति। अथवा उपरिष्टाद् योगविभागः इति समाधानान्तरं सप्तमाध्याये द्वितीयपादे अष्टन आविभक्तौ रायः हलि इति योगविभागः क्रियते। रायो हलि इति एकमेव सूत्रं, परन्तु रायः हलि इति योगविभागः क्रियते। हलि इति उभयोः शेषः, अष्टना विभक्तौ इत्यत्रापि शेषः, रायः इत्यत्रापि शेषः। एवञ्च अष्टन आविभक्तौ इति सूत्रेण विधीयमानम् आत्वं हलादौ विभक्तौ परतः भवति इति कृत्वा अष्टन् आम् इत्यवस्थायां
किं भवति हलादौ विभक्तौ आत्वमित्युक्तत्वात् प्रथमतः षट्चतुर्भ्यश्च इति सूत्रेण नुडागमः कर्तव्यः। एवञ्च नुडागमानन्तरं हलादि विभक्तेः परत्वात् अष्टन आविभक्तौ इति सूत्रेण आत्वं भवति, अष्टानामिति रूपं सिद्ध्यति। यदि हलादौ विभक्तौ आत्वं विधीयेत तर्हि प्रियाष्टौ प्रियाष्टाः इति रूपे न सिद्ध्यतः। तत्र हलादिविभक्तेः परत्वाभावात् कथं वा आत्वं भवति इत्युक्तौ यथा लक्षणमप्रयुक्ते इति समाधानमुक्तं भाष्ये। इदानीं सामान्यतः अस्य सूत्रस्य अर्थः विव्रियते। तत्र श्नान्ता षट् इत्यत्र शुच नश्च श्नौ श्नौ अन्तौ यस्याः सा श्नान्ता बहुगणवतुडति संख्या इति सूत्रात् संख्या इत्यनुवर्तते। एवञ्च शान्ता नान्ता च या संख्या तादृश संख्यावाचकस्य षट्संज्ञा स्यात् इति सूत्रस्य अर्थः। तत्र पञ्चन् शब्दः नकारान्तः संख्यावाचकः, अतः अनेन सूत्रेण पञ्चन् शब्दस्य षट्संज्ञा भवति। एवञ्च पञ्चन् शब्दात् जस् प्रत्यये शस् प्रत्यये वा षड्भ्यो लुकु इति सूत्रेण तयोः लुकि पञ्च इति रूपं भवति। एवं षष् शब्दः षकारान्तः संख्यावाचकः, अतः अनेन सूत्रेण तस्य षट्संज्ञायां तस्मात् परस्य जस् प्रत्ययस्य अथवा शस् प्रत्ययस्य षड्भ्यो लुकु इति सूत्रेण लुक् भवति, षट् इति रूपं भवति। अस्मिन् सूत्रे संख्या इति पदम् अनुवृत्तम्। एवञ्च पामानः विप्रुषः इत्यादौ पामन् शब्दस्य विप्रुष शब्दस्य च षट्संज्ञा न प्रवर्तते। कुतः? संख्यावाचकत्वाभावात्। यदि पामन् शब्दस्य विप्रुष शब्दस्य च षट्संज्ञा स्यात् तर्हि ताभ्यां शब्दाभ्यां परस्य जसः अथवा शसः लुक् स्यात्, पामानः विप्रुषः इति रूपे न सिद्ध्यतः। अतः संख्यापदम् अनुवर्तम्। एवञ्च पामन् विप्रुष शब्दयोः संख्यावाचकत्वाभावात् षट्संज्ञा न भवति, जससोः लुकु न प्रवर्तते। एवञ्च इदमेव प्रयोजनं संख्या इति पदस्य अनुवृत्तेः। एवञ्च अयञ्च सामान्यतः सूत्रस्य अर्थः भवतां सौकर्याय मया उक्तः। इदानीं षट्संज्ञायाम् उपदेशवचनम् इति वार्तिकमारब्धं महाभाष्ये। षट्संज्ञायाम् अर्थात् श्नान्ता षट् इति सूत्रेण या षट्संज्ञा उच्यते तस्याम् उपदेशवचनं कर्तव्यम् इति वार्तिकस्य अर्थः। किं प्रयोजनं? शताद्यष्टनोः नुम् नुडर्धम् इति। तत्र शतानि सहस्राणि इत्यादौ नुमनन्तरं षट्संज्ञा प्रवर्तते, तस्याः निवृत्तिरेव प्रयोजनम् उपदेशवचनस्य इति। तत्र मया विवरणं दीयते। शत शब्दात् जस् प्रत्यये शत जस् इति स्थिते जससोऽसिः इति सूत्रेण सि आदेशे शत इ इति जाते, नपुंसकस्य झलचः इति सूत्रेण नुमागमे शतन् इ इति जाते, सर्वनामस्थाने च संबुद्धौ इति सूत्रेण उपधादीर्घे शतानि इति रूपं भवति। एवमेव सहस्राणि इत्यत्रापि सहस्रजस् इति स्थिते जससोऽसिः इति सूत्रेण शि आदेशे सहस्र इ इति स्थिते शि सर्वनामस्थानमिति शि इत्यस्य सर्वनामस्थानसंज्ञायां नपुंसकस्य झलचः इति सूत्रेण नुमागमे सहस्रन् इ इति जाते, पूर्ववत् उपधादीर्घे नत्वे च कृते सहस्राणि इति रूपं भवति। अत्र शतान् इ सहस्रान् इ इत्यवस्थायाम् अथवा नुमनन्तरं शतन् इ
सहस्रन् इ इत्यवस्थायां वा तत्र नकारान्त संख्यावाचकत्वात् अनयोः शब्दयोः शतन् सहस्रन् इति शब्दयोः संख्यावाचकत्वात् नकारान्तत्वाच्च श्नान्ता षट् इति सूत्रेण षट्संज्ञा प्रवर्तते। षट्संज्ञायां प्रवृत्तायां को दोषः इत्युक्तौ षड्भ्यो लुकु इति सूत्रेण जस्ससोः लुगापत्तिः दोषः। अतः षट्संज्ञायाम् उपदेशवचनं कर्तव्यम्। उपदेशे शान्ता नान्ता च या संख्या सा षट्संज्ञा स्यात् इत्युक्तत्वात् अत्र उपदेशे इत्युक्तौ शतशब्दः सहस्रशब्दश्च उपदेशे वर्तेते। अतः उपदेशे नकारान्तत्वाभावात् शतन् सहस्रन् इत्यस्य षट्संज्ञा न प्रवर्तते। षट्संज्ञायाम् अप्रवृत्तायां षड्भ्यो लुकु इति सूत्रेण लुक् न प्रवर्तते। एवमेव उपदेशवचनस्य अन्यत् प्रयोजनम् अष्टानाम् इत्यत्र षट्संज्ञा प्रवृत्तिः प्रयोजनं। पूर्वत्र शतानि सहस्राणि इत्यत्र षट्संज्ञा निवृत्तिः प्रयोजनम्। अष्टानाम् इत्यत्र षट्संज्ञा प्रवृत्तिः प्रयोजनं। कथमित्युक्तौ अष्टन् शब्दात् षष्ठी विभक्ति बहुवचने आम् प्रत्यये अष्टन् आम् इति स्थिते तत्र नुमागमः प्राप्तः। अष्टन आविभक्तौ इति सूत्रेण आकारादेशश्च प्राप्तः। तत्र परत्वात् नित्यत्वाच्च प्रथमतः अष्टन आविभक्तौ इति सूत्रेण नकारस्य आकारादेशे कृते सवर्णदीर्घे अष्टा आम् इति स्थिते इदानीम् अष्टा इत्यस्य संख्यावाचकत्वेपि नकारान्तत्वाभावात् श्नान्ता षट् इति सूत्रेण षट्संज्ञा न प्रवर्तेत। यदि षट्संज्ञा न स्यात् तर्हि षट्चतुर्भ्यश्च इति सूत्रेण आमः नुडागमो न स्यात्। अष्टानाम् इति रूपं न सिद्ध्येत्। अतः उपदेशवचनं कर्तव्यम्। उपदेशे नकारान्तस्य षट्संज्ञा इत्युक्तत्वात् अष्टा इति अस्याम् अवस्थायां नकारान्तत्वाभावेपि उपदेशे अष्टन् इत्युपदेशे नकारान्तत्वात् षट्संज्ञायां षट्चतुर्भ्यश्च इति सूत्रेण नुडागमः सिद्धो भवति। अष्टानाम् इति रूपं सिद्धं भवति। एवं रीत्या षट्संज्ञायाम् उपदेशवचनस्य अतिव्याप्तिवारणं प्रयोजनं शतानि सहस्राणि इत्यत्र एवं अव्याप्तिवारणं प्रयोजनम् अष्टानाम् इत्यत्र इति भवद्भिः ज्ञातव्यम्। एतावत्पर्यन्तं शतानि सहस्राणि इत्यादौ षट्संज्ञा निवृत्त्यर्थम् एवं अष्टानाम् इत्यत्र षट्संज्ञा प्रवृत्त्यर्थं सूत्रे उपदेशवचनं कर्तव्यम् इत्युक्तम्। इदानीं तस्य प्रत्याख्यानं क्रियते। अर्थात् उपदेशवचनं नावश्यकम् इत्युच्यते। उक्तं वा इति भाष्ये उक्तम्। किमुक्तम् इत्युक्तौ शतानि सहस्राणि इत्यत्र यथा षट्संज्ञा न भवति तथा उक्तम् इति। अर्थात् सन्निपातपरिभाषया तत्र षट्संज्ञा निवृत्तिः भवति इति आशयः। कथमित्युक्तौ सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति परिभाषा। सन्निपातः इत्युक्तौ द्वयोः सम्बन्धः। लक्षणमित्यस्य निमित्तम् इत्यर्थः। सन्निपातः लक्षणं यस्य सः सन्निपातलक्षणः। विधिः इत्यस्य कार्यम् इत्यर्थः। एवं सन्निपातलक्षणो विधिः अनिमित्तं नाम निमित्तं न भवति। कस्य? तद्विघातस्य। तं विहन्ति इति तद्विघातः इति कर्मण्यण् इति सूत्रेण अण् प्रत्यये हनुधातोः अण् प्रत्यये तद्विघातः इति रूपं भवति। तं विहन्ति, तं सन्निपातं यद्विहन्ति तस्य निमित्तं न भवति इति परिभाषायाः अर्थः। इदानीं
प्रकृते समन्वयः क्रियते। शतानि सहस्राणि इत्युक्तौ शत जस् सहस्र जस् इत्यवस्थायां जस्सोऽसिः इति सूत्रेण षि आदेशे शत इ सहस्र इ इति जाते षि सर्वनामस्थानम् इति सूत्रेण षि इत्यस्य सर्वनामस्थान संज्ञायां तदानीं षि प्रत्ययम् अथवा षि आदेशं मया प्रत्ययमिति कुतः उक्तं? स्थानिवद्भावेन प्रत्ययत्वं तत्र वर्तते इति अभिप्रायेण। अतः षि प्रत्ययम् इत्युक्तावपि भवतां सन्देहः मा भूत्। एवञ्च शता इ सहस्र इ इत्यवस्थायां षि प्रत्ययं निमित्तीकृत्य जातः नपुंसकस्य झलचः इति सूत्रेण नुमागमः। शतन् इ सहस्रन् इ इति जाते सोऽयं नुमागमः षट्संज्ञा संपादनद्वारा षड्भ्यो लुकु इति सूत्रेण जस्सोः लुग् निमित्तं न भवति। सन्निपातपरिभाषया अत्र षट्संज्ञायाः वारणं भवति। एवञ्च तत्र सन्निपातपरिभाषया षड्भ्यो लुकु इति सूत्रेण लुक् न भवति इति यदि भवद्भिरुच्यते तर्हि प्रयोजनाभावात् षट्संज्ञापि न प्रवर्तते इति अस्माभिः ज्ञातव्यम्। एवञ्च सन्निपातपरिभाषया शतानि सहस्राणि इत्यत्र लुग् न भवति, षट्संज्ञा च न भवति। अतः शतानि सहस्राणि इत्यादौ षट्संज्ञा निवृत्त्यर्थं सूत्रे अस्मिन् उपदेशवचनं नैव कार्यम्। अष्टानामित्यादौ षट्संज्ञा प्रवृत्त्यर्थमपि श्नान्ता षट् इति सूत्रे उपदेशवचनं नैव कार्यम् इति इदानीं प्रतिपाद्यते। अष्टानामित्यत्र कृतात्वस्य अष्टा इत्यस्य षट्संज्ञा प्राप्त्यर्थम् उपदेशवचनं नैव कर्तव्यम् इति। कथं ज्ञायते इत्युक्तौ अष्टनो दीर्घात् इति सूत्रस्थं दीर्घग्रहणमेव ज्ञापकम्। किम्? अष्टानामित्यादौ अष्टा आम् इत्यवस्थायां कृतात्वस्यापि षट्संज्ञा भवति इति। कथं ज्ञापकम् इत्युक्तौ मया इदं प्रतिपाद्यते। अष्टनो दीर्घात् इति सूत्रं वर्तते। सूत्रस्य कोऽर्थः? दीर्घान्तात् अष्टनः परा शसादि विभक्तिः उदात्ता स्यात् इति सूत्रस्य अर्थः। अष्टाभिः अष्टासु इत्युदाहरणम्। तत्र अष्टन्भिस् इत्यवस्थायाम् अष्टन आविभक्तौ इति सूत्रेण नकारस्य आत्वे अकस्सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घे अष्टाभिस् इति जाते अत्र दीर्घान्तात् अष्टनः परा विभक्तिः भिस् विभक्तिः तस्याः उदात्तस्वरः भवति। एवमेव अष्टन् शब्दात् सप्तमी बहुवचने सुप्रत्यये अष्टन् सु इति स्थिते अत्रापि अष्टन आविभक्तौ इति सूत्रेण नकारस्य आत्वे सवर्णदीर्घे अष्टासु इति जाते दीर्घान्तात् अष्टनः इत्युक्तौ अष्टा इत्यस्मात् परा शसादि विभक्तिः इत्युक्तौ सुप् विभक्तिः उदात्त स्वरविशिष्टा भवति इति सूत्रस्य अर्थः, सूत्रस्य उदाहरणञ्च। तत्र अष्टनो दीर्घात् इति इत्यत्र दीर्घग्रहणात् ज्ञापकात् अयं दीर्घः नाम अष्टन आविभक्तौ इति सूत्रेण विधीयमानः दीर्घः वैकल्पिकः इति तु वर्तते। तत्र दीर्घग्रहणमेव ज्ञापकमिति वर्तते। एवञ्च यदा अष्टन आविभक्तौ इति सूत्रेण दीर्घः न प्रवर्तते तदा अष्टन्भिस् अष्टन्सु इत्यवस्थायां नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नलोपे अष्टभिः अष्टसु इत्यवस्थायां झल्युपोत्तमम् इति सूत्रेण उपोत्तमस्वरः प्रवर्तते। तस्य सूत्रस्य अयमर्थः।
षट्त्रिचतुर्भ्यः या झलादिः विभक्तिः तदन्ते पदे उपोत्तमम् उदात्तं भवति इति सूत्रस्य अर्थः। अत्र षट् संज्ञकः शब्दः अष्टन् शब्दः तस्मात् परः झलादि विभक्तिः इत्युक्तौ भिस् विभक्तिः सुविभक्तिश्च तदन्ते पदे इत्युक्तौ अष्टभिः इति पदे अष्टसु इति पदे उपोत्तमस्य प्रथम अकारस्य उदात्तस्वरः भवति इति सूत्रस्य अर्थः। अत्र अष्टनो दीर्घातिथि विभक्तिस्वरस्तु न प्रवर्तते। कुतः? दीर्घातिथि तत्र वर्तते, अत्र दीर्घः नास्ति, ह्रस्वः अस्ति, अष्टभिः अष्टसु इति। इदानीम् अष्टनो दीर्घातिथि सूत्रे दीर्घग्रहणं कुत्र ज्ञापकमिति अस्माभिः उक्तम्? अष्टानामित्यादौ कृतात्वस्यापि षट्संज्ञा भवति इत्यत्र ज्ञापकम् इत्युक्तम्। इदानीम् अयि भोः, यदि दीर्घग्रहणम् अथवा यदि कृतात्वस्य षट्संज्ञा न प्रवर्तते चेत् अष्टनो दीर्घात् इत्यत्र दीर्घग्रहणं व्यर्थम्। कथं? पश्यन्तु, अष्टाभिः अष्टासु इत्यत्र अस्माभिः अष्टना विभक्तौ इति आत्वं कृतं किल? अष्टाभिः अष्टासु इति जातं किल? अत्र षट्संज्ञा यदि न प्रवर्तते तर्हि अत्र झल्युपोत्तमम् इति उपोत्तमस्वरस्य प्राप्तिः नास्ति षट्संज्ञकत्वाभावात्। किन्तु अष्टनः इति सूत्रेण विभक्त्युदात्तस्वरः प्रवर्तते। कुत्र? अष्टाभिः अष्टासु इत्यत्र। अष्टभिः अष्टसु इत्यत्रापि यद्यपि अष्टनः इति सूत्रेण विभक्त्युदात्तस्वरः प्राप्नोति, तथापि परत्वात् झल्युपोत्तमम् इति सूत्रेण उपोत्तम उदात्तस्वरः प्रवर्तते। एवञ्च इष्टं रूपं सिद्धं। कुतः? अष्टनो दीर्घात् इत्यत्र दीर्घग्रहणं व्यर्थमेव। तत् व्यर्थं सत् ज्ञापयति कृतात्वस्यापि षट्संज्ञा प्रवर्तते इति। एवञ्च इदानीं किं जातं? यथा अष्टभिः अष्टसु इत्यत्र षट्संज्ञा वर्तते यत्र तत्र एवं कृतात्वस्य अष्टाभिः अष्टासु इत्यत्र षट्संज्ञा यत्र वर्तते तत्र उभयत्रापि विशेषविहितत्वात् अष्टनः इति सूत्रात् विभक्त्युदात्तस्वरः प्राप्तः अपवादशास्त्रत्वात्। अष्टभिः अष्टसु इत्यत्र उपोत्तम उदात्तस्वरः इष्टः, परन्तु तत्रापि अष्टनः इति सूत्रात् विभक्त्युदात्तस्वरः प्राप्नोति। तत्र विभक्त्युदात्तस्वर निवृत्त्यर्थं दीर्घग्रहणं चरितार्थम्। दीर्घादित्युक्तत्वात् अष्टाभिः अष्टासु इत्यत्रैव विभक्त्युदात्तस्वरः प्रवर्तते। अष्टभिः अष्टसु इत्यत्र दीर्घस्य अभावात् न प्रवर्तते। अतः झल्युपोत्तमम् इति सूत्रेण उपोत्तम उदात्तस्वर एव प्रवर्तते। एवञ्च अष्टनो दीर्घादित्यत्र दीर्घग्रहणं कुत्र ज्ञापकं? कृतात्वस्यापि षट्संज्ञा प्रवर्तते इति। एवञ्च अष्टानाम् इत्यत्र अष्टा आम् इत्यवस्थायां कृतात्वस्यापि अष्टा इत्यस्य षट्संज्ञा प्रवृत्तेः षट्चतुर्भ्यश्च इति सूत्रेण नुडागमः प्रवर्तते। अष्टानामिति रूपसिद्धिः। अष्टानाम् इत्यादौ अष्टा आम् इत्यवस्थायां षट्संज्ञा प्रवृत्त्यर्थं परिहारान्तरमुच्यते महाभाष्ये। तथा हि श्नान्ता षट् इति सूत्रे आकारोऽपि निर्दिश्यते। तदानीं
शुच नश्च आश्च श्नाः श्नाः अन्ताः यस्याः सा श्नान्ता षकारान्ता नकारान्ता आकारान्ता च संख्या षट्संज्ञा भवति इति सूत्रार्थः फलितः। एवञ्च अष्टा आम् इत्यवस्थायाम् अष्टा इत्यस्य आकारान्तस्यापि षट्संज्ञा सिद्ध्यति, न कोऽपि दोषः। परन्तु आकारनिर्देशपक्षे सधमादो द्युम्न एकास्ताः इत्यादि वेदमन्त्रे एकाः इति प्रयोगः कथमुपपद्यते इति शङ्का वर्तते। एक शब्दात् स्त्रीलिङ्गे टापि सवर्णदीर्घे एका इति जाते, तस्मात् शब्दात् जस् प्रत्यये एकाः इति रूपं भवति। परन्तु एका इत्यस्य आकारान्त संख्यावाचकत्वात् षट्संज्ञायां षड्भ्यो लुकु इति सूत्रेण जसः लुगापत्तिः दोषः। तत्र एकाः इत्यत्र षट्संज्ञायां लुगापत्तिः चुक्तं किल, नैव दोषः। एकशब्दोऽयं बहुवर्धः वर्तते, अस्त्येव संख्यापदं वर्तते। एकः द्वौ बहवः इति अस्ति असहायवाची एकशब्दः वर्तते। एकाग्नयः एकहलानि एकाकिभिः क्षुद्रकैः जितमिति। तत्र एकाकिभिः इत्युक्तौ कोऽर्थः, असहायैरित्यर्थः। अस्ति अन्यार्थे एकशब्दः, प्रजामेका रक्षति ऊर्जमेका इति। तत्र एका इत्यस्य अन्या इत्यर्थः। तत् यः अन्यार्थे एकशब्दः वर्तते तस्य एष प्रयोगः इति कृत्वा एकाः इति वेदमन्त्रे न जुसः लुगापत्तिः दोषः। कुतः? तत्र अन्यार्थवाचकत्वमस्ति, तत्र अन्यार्थवाचकत्वमस्ति, संख्यावाचकत्वं नास्ति इति कृत्वा तत्र न दोषः। अतः श्नान्ता इत्यत्र आकारनिर्देशेऽपि एका इत्यत्र न दोषः। अयि भोः, श्नान्ता इत्यत्र आकारनिर्देशे एका इत्यत्र दोषः वारितः, परन्तु द्वाभ्याम् इत्यत्र द्वा इत्यस्य षट्संज्ञापत्तिः दोषः। द्विशब्दात् भ्यां प्रत्यये त्यदादीनामः इति सूत्रेण अत्वे पररूपे द्वा भ्याम् इति जाते स्त्रीत्वे तत्र टापि सवर्णदीर्घे द्वा भ्याम् इति जाते आकारान्त संख्यावाचकत्वात् द्वा इत्यस्य यदि षट्संज्ञा स्यात् तर्हि षट्त्रिचतुर्भ्यो हलाधिः इति सूत्रेण भ्यामः षट्स्वरापत्तिः दोषः। अतः अयं दोषः वर्तते इति कृत्वा आकारनिर्देशः अस्मिन् सूत्रे नैव क्रियते। अतः द्वाभ्याम् इत्यत्र न षट्संज्ञापत्तिः दोषः। तर्हि यदि आकारनिर्देशः न क्रियते तर्हि अष्टानाम् इत्यत्र अष्टा इत्यस्य कथं वा षट्संज्ञा सिद्ध्यति इत्युक्तौ योगविभागः क्रियते, सप्तमे योगविभागः करिष्यते इति भाष्यम्। तत्र सप्तमाध्याये प्रथमपादे अष्टाभ्य औष् इति सूत्रानन्तरं षड्भ्यो लुकु इति सूत्रं वर्तते किल, तत्र षड्भ्यः इति योगविभागः क्रियते। कोऽर्थः? षड्भ्यश्च यदुक्तं तदष्टाभ्योऽपि भवति इति सूत्रस्य अर्थः। एवञ्च अष्टानाम् इत्यत्र अष्टा आम् इत्यवस्थायां नुडागमसिद्धिः अष्टानाम् इति रूपं भवति। अनन्तरं लुक् इति विभक्तं सूत्रं, तस्य कोऽर्थः? षड्भ्यः परयोः जस्ससोः लुक् स्यात् इति सूत्रस्य अर्थः। अतः अष्टानाम् इति अनेन योगविभागेन रूपसिद्धिः इति मया प्रतिपादितम्। उपरिष्टात् योगविभागः करिष्यते, अतः अष्टानाम् इत्यत्र षट्संज्ञा सिद्ध्यति इति अन्यः उपायः इदानीं प्रतिपाद्यते। अष्टन आविभक्तौ इति सप्तमाध्याये द्वितीयपादे वर्तते।
अनन्तरं रायो हलि इति सूत्रं वर्तते किल, तत्र रायः इति योगविभागः क्रियते। रै शब्दस्य आत्वं स्यात् इति सूत्रस्य अर्थः विभक्तौ परतः। अनन्तरं हलि इति सूत्रम्, इदं च हलि इति सूत्रम् उभयोः शेषः, नाम अष्टन आविभक्तौ इत्यत्रापि शेषः, रायः इत्यत्रापि शेषः। रै शब्दस्य आत्वं हलादौ विभक्तौ इत्यर्थः, एवमेव अष्टनः आत्वं हलादौ विभक्तौ परतः इत्यर्थः। एवञ्च अष्टन् आम् इत्यवस्थायां प्रथमतः नुडागमः अवश्यं कर्तव्यः। अष्टन् नाम् इति स्थिते तदानीं हलादि विभक्तेः परत्वात् अष्टन आविभक्तौ इति सूत्रेण आत्वे अष्टानामिति रूपं भवति। तर्हि अयिभोः हलादौ विभक्तौ इति यदि भवद्भिः उच्यते तर्हि अष्टौ इत्यत्र कथं जस्सोः परयोः आत्वं कथम् उपपद्येत इत्युक्तौ अष्टाभ्य औष् इत्यत्र अष्टाभ्यः इति दीर्घग्रहणात् आत्वकरणात् अष्टाभ्यः इति आत्वकरणात् ज्ञापकात् जस्सोः परयोरपि अर्थात् हलादौ विभक्तौ परत्वाभावेपि तत्र आत्वं भवति इति अस्माभिः अवश्यं ज्ञातव्यम्। अयिभोः इदानीं भवद्भिः किमुक्तम्? अष्टन आविभक्तौ इत्यनन्तरं रायः हलि इति योगविभागं कृत्वा हलादौ विभक्तौ परतः अष्टनः आत्वं भवति इत्युक्तं किल। तदानीं प्रियाष्टौ प्रियाष्टाः इति रूपं कथं सिद्ध्यति? प्रियाः अष्टौ यस्य सः इत्यर्थे बहुव्रीहि समासे प्रियाष्टन् इति शब्दात् औ प्रत्यये जस् प्रत्यये च प्रियाष्टन् औ प्रियाष्टन् अस् इति स्थिते तत्र हलादि विभक्तेः परत्वाभावात् कथं वा अष्टन आविभक्तौ इति सूत्रं प्रवर्तेत, कथं वा आत्वं प्रवर्तेत? किं भवति? प्रियाष्टन् औ इत्यवस्थायां प्रियाष्टन् अस् इत्यवस्थायां सर्वनामस्थाने च संबुद्धौ इति सूत्रेण उपधादीर्घे प्रियाष्टानौ प्रियाष्टानः इति रूपे स्याताम् इति दोषः वर्तते किल इत्युक्तौ भाष्ये इदमुक्तं यथा लक्षणम् अप्रयुक्ते इत्युक्तम्। अप्रयुक्ते इत्युक्तौ यस्य विशिष्टः प्रयोगः न स्मर्यते अथवा प्रयोग निषेध स्मृतिः नास्ति तदप्रयुक्तं तत्र यथालक्षणम् इति मन्तव्यम् इति। यथालक्षणम् इत्यत्रापि व्याख्याद्वयमस्ति। लक्षणमनतिक्रम्य यथालक्षणमिति एकः अर्थः। अस्मिन्नर्थे अस्मिन् अप्रयुक्त शब्दविषये लक्षणम् अनतिक्रम्य तत्र वक्तव्यमिति कृत्वा प्रियाष्टानौ प्रियाष्टानः इति रूपे एव भवतः तत्रैव इष्टता भवति इति वक्तव्यम् इति। अन्यः अर्थः लक्षणस्य अभावः अलक्षणम् तस्य योग्यता यथालक्षणम् इति। यथा अलक्षणं यथालक्षणम् इति द्वितीय व्याख्यानम्। अस्मिन् अप्रयुक्त विषये लक्षणाभावस्यैव योग्यता इत्यर्थः। अर्थात् एते रूपे अनिष्टे एव प्रियाष्टानौ प्रियाष्टानः इति रूपे अनिष्टे एव तत्र किं भवति तत्र इदं शास्त्रं तत्र न प्रवर्तते। प्रियाष्टौ प्रियाष्टाः इत्यत्र कथं वा तत्र रूपं भवति इति भवद्भिः पृष्टं किल। तत्र किमुच्यते? यथालक्षणम् अप्रयुक्ते इति। तत्र अप्रयुक्ते एतयोः रूपयोः प्रियाष्टानौ प्रियाष्टानः इति रूपयोः अनिष्टत्वमेव इति समाधानम्।